श्रीं सुगुत्यै नमः ॐ ऐं ह्रीं श्रीं दुर्गायै नमः ॐ ऐं ह्रीं श्रीं कुलसुन्दर्यै नमः ॐ ऐं ह्रीं श्रीं ॐ ऐं ह्रीं श्रीं ज्वालामालिन्यै नमः ॐ ऐं ह्रीं श्रीं चित्रायै नमः ॐ ऐं ह्रीं श्रीं महालक्ष्यायै नमः ॐ ऐं ह्रीं श्रीं परमह्रीं श्रीं मित्रशमये नमः ॐ ऐं ह्रीं श्रीं सत्यशमये नमः ॐ ऐं ह्रीं श्रीं श्रीं गादावृत्यै नमः ॐ ऐं ह्रीं श्रीं धर्माचार्यविजये नमः ॐ ऐं ह्रीं श्रीं मुक्तदेशीश्वरविजये नमः ॐ ऐं ह्रीं श्रीं देवगणानाथविजये नमः ॐ ऐं ह्रीं श्रीं विष्णुदेवविजये नमः ॐ ऐं ह्रीं श्रीं प्रभाकरदेवविजये नमः ॐ ऐं ह्रीं श्रीं रत्नदेवविजये नमः ॐ ऐं ह्रीं श्रीं श्रीरामानन्दविजये नमः ॐ ऐं ह्रीं श्रीं मणिमध्वये नमः ॐ ऐं ह्रीं श्रीं लिखिमध्वये नमः ॐ ऐं ह्रीं श्रीं गिरिमध्वये नमः ॐ ऐं ह्रीं श्रीं महिमाध्वये नमः ॐ ऐं ह्रीं श्रीं प्राप्तिसिद्धये नमः ॐ ऐं ह्रीं श्रीं विसिद्धसिद्धये नमः ॐ ऐं ह्रीं श्रीं विसिद्धसिद्धये नमः ॐ ऐं ह्रीं श्रीं प्राकाशसिद्धये नमः ॐ ऐं ह्रीं श्रीं भक्तिसिद्धये नमः ॐ ऐं ह्रीं श्रीं ख्यातमार्गे नमः ॐ ऐं ह्रीं श्रीं वैष्णव्ये नमः ॐ ऐं ह्रीं श्रीं माराख्ये नमः ॐ ऐं ह्रीं श्रीं महेन्द्रिये नमः ॐ ऐं ह्रीं श्रीं चामुण्डायै नमः ॐ ऐं ह्रीं श्रीं महालक्ष्म्ये नमः ॐ ऐं ह्रीं श्रीं दुर्गुंसौम्ये नमः ॐ ऐं ह्रीं श्रीं दुर्वज्राम्ये नमः सर्वज्राम्ये नमः ॐ ऐं ह्रीं श्रीं दुर्वाकशिन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्वसिन्धज्ञे नमः ॐ ऐं ह्रीं श्रीं दुर्वोन्मादिन्ये नमः ॐ ऐं ह्रीं श्रीं सर्वमहांशाय नमः ॐ ऐं ह्रीं श्रीं दुर्वखेतज्ञे नमः ॐ ऐं ह्रीं श्रीं दुर्वबीजाय नमः ॐ ऐं ह्रीं श्रीं दुर्वयोम्ये नमः ॐ ऐं ह्रीं श्रीं सर्वत्रखण्डाय नमः ॐ ऐं ह्रीं श्रीं त्रैलोक्यमोहनचक्रस्वामिन्ये नमः ॐ ऐं ह्रीं श्रीं अहङ्काराकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं चित्ताकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं स्पर्शाकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं रूपाकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं रसाकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं गन्धाकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं चित्ताकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं धैर्याकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं स्मृत्याकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं नामाकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं बीजाकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं मात्राकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं अमृताकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं जलीलाकर्षिण्ये नमः ॐ ऐं ह्रीं श्रीं सर्वाचार्यचक्रस्वामिन्ये नमः ॐ ऐं ह्रीं श्रीं गुप्तयोगिन्ये नमः ॐ ऐं ह्रीं श्रीं मलङ्गकुसुमाय नमः ॐ ऐं ह्रीं श्रीं मलङ्गमेखलाय नमः ॐ ऐं ह्रीं श्रीं मलङ्गमुद्राय नमः ॐ ऐं ह्रीं श्रीं मलङ्गमुद्राय नमः ॐ ऐं ह्रीं श्रीं मलङ्गरेखाय नमः ॐ ऐं ह्रीं श्रीं मलङ्गवेगिन्ये नमः ॐ ऐं ह्रीं श्रीं मलङ्गाङ्गाय नमः ॐ ऐं ह्रीं श्रीं मलङ्गमालिन्ये नमः ॐ ऐं ह्रीं श्रीं सर्वसंक्षोभणचक्रवाहकालिन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्जम्बोहिन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्स्तम्भिन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्जम्भिन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्वसिन्धज्ञे नमः ॐ ऐं ह्रीं श्रीं दुर्वञ्जिन्ये नमः ॐ ऐं ह्रीं श्रीं सर्वसम्पत्तिपूर्ण्ये नमः ॐ ऐं ह्रीं श्रीं दुर्वन्त्रविद्ये सर्वसौभाग्यदायिन्ये नमः ॐ ऐं ह्रीं श्रीं सर्वार्थसाधकचक्रस्वामिन्ये नमः ॐ ऐं ह्रीं श्रीं गुरोत्तीर्णयोगिन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्वज्ञाय नमः ॐ ऐं ह्रीं श्रीं दुर्शक्त्यै नमः ॐ ऐं ह्रीं श्रीं दुर्वैश्वर्यप्रदायिन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्विज्ञानविद्ये नमः ॐ ऐं ह्रीं श्रीं दुर्व्याख्यानादिन्ये नमः ॐ ऐं ह्रीं श्रीं सर्वाधारस्वरूपाय नमः ॐ ऐं ह्रीं श्रीं सर्वभावहराय नमः ॐ ऐं ह्रीं श्रीं सर्वानन्दविद्ये नमः ॐ ऐं ह्रीं श्रीं सर्वरक्षास्वरूपिण्ये नमः ॐ ऐं ह्रीं श्रीं सर्वरक्षाचक्रस्वामिन्ये नमः ॐ ऐं ह्रीं श्रीं जगद्भैरविन्ये नमः ॐ ऐं ह्रीं श्रीं वशिन्ये नमः ॐ ऐं ह्रीं श्रीं कामेश्वर्ये नमः ॐ ऐं ह्रीं श्रीं मोदिन्ये नमः ॐ ऐं ह्रीं श्रीं मोगलाय नमः ॐ ऐं ह्रीं श्रीं मोराय नमः ॐ ऐं ह्रीं श्रीं जैन्ये नमः ॐ ऐं ह्रीं श्रीं दुर्वेश्वर्ये नमः ॐ ऐं ह्रीं श्रीं गौरिन्ये नमः ॐ ऐं ह्रीं श्रीं सर्वरोगहरचक्रस्वामिनः ॐ ऐं ह्रीं श्रीं सर्वसिद्धिप्रदचक्रस्वामिन्ये नमः ॐ ऐं ह्रीं श्रीं अग्रहस्योगिन्ये नमः ॐ ऐं ह्रीं श्रीं श्रीश्रीमहाभट्टारकाय नमः ॐ ऐं ह्रीं श्रीं सर्वानन्दमयचक्रस्वामिन्ये नमः ॐ ऐं ह्रीं श्रीं परावरहस्योगिन्ये नमः ॐ ऐं ह्रीं श्रीं द्रुवडाय नमः ॐ ऐं ह्रीं श्रीं द्रुवडेश्ये नमः ॐ ऐं ह्रीं श्रीं द्रुवसुन्दर्ये नमः ॐ ऐं ह्रीं श्रीं द्रुवडवासिन्ये नमः ॐ ऐं ह्रीं श्रीं द्रुवडाश्रिताय नमः ॐ ऐं ह्रीं श्रीं द्रुवडमान्ये नमः ॐ ऐं ह्रीं श्रीं द्रुवडाध्याय नमः ॐ ऐं ह्रीं श्रीं द्रुवडाम्बाय नमः ॐ ऐं ह्रीं श्रीं महात्रिपुरसुन्दर्ये नमः ॐ ऐं ह्रीं श्रीं महामहेश्वर्ये नमः ॐ ऐं ह्रीं श्रीं महामहाशयाय नमः
Sanjay
क्षेम महिमात्यं परमदशालिनी रुद्रविद्याङ्गे जाम्बे समप्रिया नालया गोर्मार्ग परसेविदा शान्त्य स्वस्तपत्रकान्तनन्दने घृणाग्नि आरणीयं दिने मातावरयाजनवासिनी अलकण्ठे कान्तपदे क्षोभने सुक्षरोपणे संज्ञाहस्तोर्दयागाग्नि रूपधारिणी प्रहरणावृदादृशेविदा ज्ञानिक्राब्जरणयास्कवर्णाजनाग्नि रूपधारिणी व्याध्यप्रशमनी सर्ववृत्तिर्वारिणी अज्ञानी कालान्तरे कमलाक्षरसेविदा क्षेमोहनी मुख्यामृणानी वित्रणोपणी मैत्रादिवासनाभ्यामः प्रलयसाक्षिणी अध्ययमारणाता मात्ता मातृका कामकोटिका स्थितान्द्रणे भावालस्तनेन्द्र प्रभा अक्षायनी दैत्यहन्त्री दक्षयज्ञवराशिनी गुरुमोत्तगरुणधि गौमाता घोजन्मभो मेघनाकान्तातिथिमण्डलपूजना साम्राज्यदानी अत्यन्तानागमेत्रार्थधात्री सावित्री अच्युतानन्दरूपिणी सरस्वती शास्त्रमयीगाम्बाप्यरूपिणी ईश्वरी साध्य करुणरूपिणी राम्बावक्यगानाध्या कमलाङ्गी गुरुप्रिया ज्ञानप्रदायिनी नारायण प्रेतान्दिव्यारणेश्वरी अस्य प्रियालिगिरिर्ज्ञानं भाग्यदोर्वादुराजनाध्वान्तरविप्रभा भगवन्वदं भोरियमुच्चितानुगुणानिका चण्डिकाचन्द्रपुण्डादृशूद्री धात्री युवगात्री अंबिकात्मिका
सर्वत्यागवामोध्याय नमः एकभद्रतन्दाय नमः एकाग्रचित्रध्यानाय नमः यजमानैजानुदाय नमः एनानुगन्धयुदाय नमः एनकोडविराजिन्य नमः एकभोगाय नमः एकरसाय नमः एकैश्वर्यप्रदाय नमः एकान्तसाम्राज्यप्रदाय नमः एकान्तपूजाय नमः एतमानप्रभाय नमः एजगणेजगीश्वर्य नमः एकवीराजिन्याय नमः एकप्राभवजान्य नमः ईगान्य नमः ईशित्र नमः ईश्वरार्थप्रदाय नमः ईश्वरज्ञोद्देश्याय नमः ईश्वरत्वविधाय नमः ईशानाब्रह्मण्य नमः ईशब्दाध्यक्षाय नमः ईक्षत्र नमः ईक्षुष्काण्डगोप्य नमः ईश्वरवल्लभाय नमः ईर्दाय नमः ईश्वरार्थाय नमः ईशान्यदेवताय नमः ईश्वरप्रेरणज्ञ नमः ईशदानवलक्ष्म्य नमः लक्ष्मागम्याय नमः रत्नकामाय नमः ददातवे नमः नरामराजलिकाय नमः लम्बोक्तादाय नमः लम्बोदरप्रसव्य नमः लभ्याय नमः लज्जाढ्याय नमः नयवर्जिताय नमः ह्रीङ्काररूपाय नमः ह्रीङ्कारलयाय नमः ह्रीङ्मदप्रियाय नमः ह्रीङ्कारबीजाय नमः ह्रीङ्कारमुद्राय नमः ह्रीङ्काररक्षाय नमः ह्रीङ्कारसुप्रीदाय नमः आदित्याय नमः अलामदारसाय नमः सकाररूपाय नमः सर्वज्ञाय नमः सर्वेश्य नमः सर्वमङ्गलाय नमः सर्वकर्त्रे नमः सर्वधात्रे नमः सर्वहर्त्रे नमः सनातन्ये नमः सर्वानुद्याय नमः सर्वाङ्गसुन्दर्ये नमः सर्वसाक्षिण्ये नमः सर्वात्मिकाय नमः सर्वसौख्यधात्रे नमः सर्वविमोहिन्ये नमः सर्वाधाराय नमः सर्वगताय नमः सखे नमः कचचिदाम्बुदाय नमः कटाक्षस्यन्ति करुणाय नमः कपालिप्राणायिकाय नमः कारुण्यविग्रहाय नमः कान्ताय नमः कान्तिधूतजपावन्ये नमः कलानाभाय नमः कम्बुकण्ठ्ये नमः कर्णज्योतवल्लभाय नमः कल्पवल्लीशोभयाय नमः कस्तूरीदृगोज्ज्वलाय नमः अकाराध्याय नमः हंसगत्ये नमः भोगाय नमः आगम्ये नमः हर्यवर्जिताय नमः हरित्पदसमाराध्याय नमः हरात्कारणाजुराय नमः हर्षप्रदाय नमः हलियारास्य अन्तुष्टाय नमः हंसमन्त्राध्वर्ये नमः आनोपादान्मुक्ताय नमः हरिण्ये नमः हरिचोदर्ये नमः आहाहुमुक्त्याय नमः आनिवृद्धवर्जिताय नमः अय्यङ्गवेण हृदयाभानाभवर्जिताय नमः लङ्घेराज्ञाय नमः लावण्यशान्त्यै नमः लघुसिद्धिदाय नमः दाक्षान्तसमुद्धाभाय नमः लक्ष्मणाग्रजपूजिताय नमः लब्धेतराय नमः लब्धशक्तिसुलभाय नमः लाङ्गलायुधाय नमः लग्नजामरहस्तस्य शारदाप्रवेदिताय नमः लज्जावदमाराध्याय नमः कम्बडाय नमः लघुलेश्वर्ये नमः लब्धमानाय नमः लब्धः ह्रीमध्याय नमः ह्रीं शिखावणय नमः ह्रीङ्गारविन्दाग्निधाय नमः ह्रीङ्गारशशिचन्द्रिकाय नमः ह्रीङ्गारभास्कररुच्ये नमः ह्रीङ्गाराम्भोजिञ्जनाय नमः ह्रीङ्गारदीर्घिकांस्य नमः ह्रीङ्गारोद्यानकेकिन्य नमः ह्रीङ्गारारण्यहरण्य नमः ह्रीङ्गारावारवल्लभ्य नमः ह्रीङ्गारमञ्जलशुक्ये नमः ह्रीङ्गाराङ्गणदेविकाय नमः ह्रीङ्गारगन्धराजिन्ये नमः ह्रीङ्गाराम्जभृङ्गिकाय नमः ह्रीङ्गारसुमनोमाध्वे नमः ह्रीङ्गारसुमञ्जिद्ये नमः सकाराख्याय नमः समरसाय नमः सकलाकमसुदाय नमः सर्ववेदान्ततात्पर्यभूमः सरकारिविध्ययाय नमः सदाशिवब्रह्मण्ये नमः सकलाधिष्ठानरूपाय नमः सत्त्वरूपाय नमः समाकृत्य नमः सर्वप्रपञ्चन्मात्रे नमः समानाधिकवर्जिताय नमः सर्वोत्तुङ्गाय नमः संगहीनाय नमः सद्गुणाय नमः सकलेश्वराय नमः ककान्ये नमः काव्यलोलाय नमः कामेश्वरमनोहराय नमः कामेश्वरप्राणाढ्य नमः कामेशोत्सङ्गवाहिन्ये नमः कामेश्वरालिङ्गिताङ्ग्ये नमः कामेश्वरसुखप्रदाय नमः कामेश्वरप्रणयिन्ये नमः कामेश्वरविलासिन्ये नमः कामेश्वरदर्शिध्ये नमः कामेश्वरमनःप्रियाय नमः कामेश्वरप्राणादाय नमः कामेश्वरविमोहिन्ये नमः कामेश्वरब्रह्मविद्याय नमः कामेश्वरभेश्वद्य नमः कामेश्वराह्लादकृत्य नमः कामेश्वरमहेश्वद्य नमः कामेश्वद्य नमः कामकोटिनिलयाय नमः काङ्क्षितार्थाय नमः नकान्ये नमः लब्धरूपाय नमः लब्धविद्य नमः लब्धवाञ्छिताय नमः लब्धवाममनोदूराय नमः लब्धाङ्गारकृत्तमाय नमः लब्धदिक्ये नमः लब्धदेहाय नमः लब्ध ईश्वरसमुन्नत्य नमः लब्धबुद्धये नमः लब्धलीलाय नमः
नमः लब्धयवत्ये नमः लब्धभोगाय नमः लब्धसुखाय नमः लब्धार्चाभ्यमृताय नमः ह्रीङ्गारमुक्तये नमः ह्रीङ्गारसुधङ्गगोदिकाय नमः ह्रीङ्गारसिद्धार्थिद्धाय नमः ह्रीङ्गारकमलेन्द्राय नमः ह्रीङ्गारमणिपाच्यये नमः ह्रीङ्गारदुर्जानिकाय नमः ह्रीङ्गारवेणकमलये नमः ह्रीङ्गारान्तरबिम्बिकाय नमः ह्रीङ्गारगोचारिताय नमः नानाविधात्मपुष्पाक्षरान्निरूपयामि नानागन्धैश्चमुदः आघ्रयस्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साज्यन्तरं Sino?